चौरम् अनेकजन्मार्जित पापचौरं चौराग्रगण्यं पुरुषं नमामि। श्रीराधिकाया हृदयस्य चौरं नवाम्बुदश्यामलकान्तिचौरम् पदाश्रितानां च समस्तचौरं चौराग्रगण्यं पुरुषं नमामि। अकिञ्चनीकृत्य पदाश्रितं य करोति भिक्षुं पथिगेहहीनं केनाप्यहो भीषणचौरैर्दृक् दृष्टः श्रुतो वा न जगत्त्रयेऽपि। यदीयनामापि हरत्यशेषं गिरिप्रसारानपि पापराशिम् आश्चर्यरूपो ननु चौरैर्दृक् दृष्टः श्रुतो वा न मया कदापि। धनं च मानं च तथेन्द्रियाणि प्राणांश्च हित्वा मम सर्वमेव पलायसि कुत्र धृतोऽद्यचौर त्वं भक्तिधाम्नासि मया निरुद्ध। छिनत्सि घोरं यमपाशबन्धं भिनत्सि भीमं भवपाशबन्धं छिनत्सि सर्वस्य समस्तबन्धं नैवात्मनो भक्तकृतं तु बन्धम्। तन्मानसे तामसराशिघोरे कारागृहे दुःखमये निबद्ध लभस्व हि चौरहरे चिराय स्वचौर्यदोषोचितमेव दण्डम्। कारागृहे वस सदा हृदये मदीये मद्भक्तिपाशदृढबन्धन निश्चलासन् त्वां कृष्ण हे प्रलयकोटिशतान्तरेऽपि सर्वस्वचौरहृदयान्महि मोचयामि।